कृणुष्वपाजः प्रजितिम् न पृथ्वीम् याहि राजेवामवा इष्वीमनुप्रजितिम् दृणानु अस्तादि विद्यारक्षस्तपिष्ठैः तव भ्रमात आशुयापतन्त्यनुस्पृशधिषतातोषु चानः पुङ्गुजग्ने जुह्वापतङ्गान् सन्दितो विसृज विश्वगुल्काः प्रतिष्ठतो विसृजतोर्णितमो भव पायुर्विशो अस्य अलभः यो नो दूरे अवसघोसो यो अन्त्यग्ने मा विष्टे ओरग्ने तिष्ठपस्यातानुष्मन्यमित्रा ओषतातिग्महेते यो नो अरातिग्मो समिधानचक्रे जीशातम् यक्षत तम् न शुष्कम् ऊर्ध्वो भव प्रतिविद्याद्यस्मदा ऋणुस्व देव्यान्यग्ने दे अवशिरातानुमे ञ्जानि वशामिम् ब्रह्मणे शक्रून्ना अग्नेत्वा तेजसा सादयामि